राजाधिराजाय प्रसन्नयसायिने नमो वयं वैश्रवणाय कुर्महे कामेन कामकामाय मह्यं कामेश्वरः वैश्रवणो तदातो कबीराय वैश्रवणाय महाराजाय नमः हरिः ओम् स्वस्ति सम्राज्यं भोज्यं सौराज्यं वैराज्यं आरवेष्टं राज्यं महाराज्यमाधिपत्यं समन्तभार्यायै स्यात् सर्वभौमा सर्वायुमातारगणाधारं दिव्येषु मुदमार्यान्तः एकनादित्यवसलोकविगतं मरुता परमेष्टार मरुदस्वासनगृहे आर्जितस्ताम्बे विश्वे देवा सभासरैति हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् हरिः ओम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम् नारायणाय च विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् महालक्ष्मै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् हरिः ओम् जलाधिनाथाय च विद्महे वरुणदेवाय च धीमहि तन्नो शूलेलाल प्रचोदयात् श्रीवन्तिकालबकुलचम्पकपाटलाब्जै पुन्नागजातकरवीररसालपुष्पै प्रलवप्रवालतुलसीदलमञ्जनेभि तां पूजयामि जगदीश्वर मे प्रसीद नानासुगन्धिपुष्पाणि रागारुद्भवानि च पुष्पाञ्जलिर्मया